नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। यथाग्नेर्दाहिका शक्तिः रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्ताम् शारदां प्रणमाम्यहम्। श्री गुरुभ्यो नमः। यह अक्त प्रत्ययस्य विषये अक्तवतु प्रत्ययस्य विषये च अस्माभिः ज्ञातम् एवं खलु। अद्य सन्नन्त यङन्त कर्मवाच्ये अक्त प्रत्ययांत शब्दानां ऋजन्त धातुभ्यः उत्पन्नानां प्रयोगः कथं भवति। प्रायः इदमेव अस्माभिः ज्ञायते खलु। यदा कर्मणि प्रत्ययः क्रियते तदा तस्य प्रयोगः कर्मवाच्ये एव भवति, कर्तृवाच्ये न भवति। किंतु कृदंत स्थले कर्म प्रत्ययांतानां कृदंत शब्दानां यदा कर्तरि विशेषणत्वं भवति, कर्मणि विशेषणत्वं भवति अथवा करणे विशेषणत्वं भवति तदा तेषां कर्तृवाच्येपि प्रयोगः भवति। कर्तृवाच्य इत्युक्ते कर्तृवाच्यस्य यद्वाक्यं तस्मिन् वाक्ये तेषां शब्दानां प्रयोगः भवति एवं खलु। अणमुल प्रत्ययस्य प्रयोगः कुत्र भवति इति ज्ञायते न एते छात्राः। कुत्र भवति अणमुल अणमुल न ज्ञायते। यथा सः वह हंस हंस कर थक गया एवं भवति खलु। सः वह हंस हंस कर थक गया। अनुवादः कः भविष्यति। सः हासं हासं अणमुल भव आभिक्षण्येणमुल। यदा आभिक्षण्यम इत्युक्ते कस्याश्चित् क्रियायाः पुनः पुनः भवनम। यदा एका क्रिया पुनः पुनः भवति तदा णमुल प्रत्ययः भवति।
अणमुल प्रत्ययान्त शब्दानां द्वित्वमपि भवति। यथा मैं स्मरण मैं रट रट कर थक गया। रटनम इत्युक्ते स्मरणम। मैं रट रट कर थक गया। किं भविष्यति? अहम स्मारं श्रान्तः अभवम। थक गया। अहम स्मारं श्रान्तः अभवम। मैं पढ़ पढ़ कर अथवा अध्ययन कर एका एव अध्ययन क्रिया बारंबारं भवति। मैं पढ़ कर समझा। लकारे प्रयोगः भवतु। अहम पाठम विषयान अजानम। वह देख देख कर बोल रहा था। हाँ हाँ, बोल रहा था कि सह दृष्टम अबदत अथवा बदनासीत। बोल रहा था। इदानीं वाक्यस्य हिंदी वाक्यस्य यथा अनुवादः अपेक्षते तदवत् अनुवादः करणीयः। स एव अनुवादः एक्युरेट भवति। एक्युरेट ज्ञायते खलु? इत्युक्ते यथा हिंदी वाक्यस्य अनुवादः भवेत् तथा एव अनुवादः भवति चेत् याथार्थ्यम् अनुवादः स भवति। यथा अर्थं वदति, यथा वर्तते तद्वदेव तस्य संस्कृत भाषायामपि यदा अनुवादः भवति तदा सः अनुवादः याथार्थ्यं भवति। वह सोच कर बोल रहा था। वद त्वं वद। न विचारम विचार। सोचना इत्युक्ते सः विचारम अवदत्। बोल रहा था। वदनासीत्। वह कह कर सुन रहा था। सः कथम न कथ धातु अस्ति खलु? तर्हि उपधा वृद्धि भविष्यति णमुल प्रत्यय काथम। अग्रे वाक्यं पूर्णं वदतु। सः वह किम णिच् भवति किंतु णमुल प्रत्ययः आर्धातुक संज्ञकः प्रत्ययः वर्तते। अणेड निटि अनिडादौ आर्धातुके प्रत्यये परतः णिचः लोपः भवति। एवं खलु? वह पढ़ कर विद्वान हुआ। एवं खलु? वह कार्य कर ज्ञायते खलु? कर करके। वह कार्य कर करके सो गया।
आ सुप्त सो गया लंग लकारे तिंगंते अशयता मैं बोल बोल कर थक गया। श्रमति भवति खलु तस्य लंग लकारे अश्रमम् अहम वादम वादम अश्रमम् एवं खलु इति एवं प्रकारेण णमुल प्रत्ययान्त शब्दानां प्रयोगः भवति। त्रिच प्रत्ययान्त शब्दानां अणमुल प्रत्ययः भिन्नः अणमुल प्रत्ययः भिन्नः अणमुल त्रिचौ इति सूत्रमस्ति खलु। तदा त्रिच प्रत्ययः कर्तरि अर्थे भवति यथा कर्ता। कर्ता इत्युक्ते करोति इति कर्ता करोति इति कारकम तर्हि धातोः कर्तरि अर्थे त्रिच प्रत्ययः भवति अथ च अणमुल प्रत्ययः भिन्नः अणमुल न अणमुल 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 प्रत्ययः भिन्नः अणमुल प्रत्ययः भिन्नः एवं खलु। तर्हि अणमुल प्रत्ययः कस्मिन् अर्थे भवति कर्तरि अर्थे। अणमुल प्रत्ययः कस्मिन् अर्थे यदा क्रियायाः पुनः पुनः आवृत्तिः द्योतिता भवति तदा अणमुल प्रत्ययः। अवगतवान् न किं किं यदा अणमुल प्रत्ययः भविष्यति तदा अन्ते मकारः नूनं भविष्यति। पाठम पाठम पाठमिति द्वितीयान्तं न वर्तते पाठमिति प्रथमान्तमेव अस्ति। पठ धातोः अणमुल प्रत्यय कृते पाठम पाठम पठ धातोः अणमुल प्रत्यय कृते पाठकः। न ज्ञातवान्? हाँ प्रत्ययः मध्ये भेदः न ज्ञायते नाम रूपे न भेदम रूपे भेदम न भवान् ज्ञातवान् वदामि। पठ धातु अस्ति खलु इदम् आदौ अवगन्तव्यम् यत्र द्वित्वं भवति शब्दस्य अन्ते म हलवर्णः मकारः भवति तदा तत्र अणमुल प्रत्ययः अस्ति इति अवगन्तव्यम्। अत्र णित् प्रत्ययः अस्ति खलु अतः उपधा वृद्धि भविष्यति चेत् पाठ अम् पाठम तर्हि पाठम इत्यत्र अन्तिमः वर्णः कः अस्ति? मकारः मकारः। तर्हि यस्य शब्दस्य एवं विधस्य यस्य शब्दस्य अन्ते मकारः स्यात् एवं खलु एवं तस्यैव शब्दस्य द्वित्वं स्यात् पाठम पाठम। णमुल प्रत्ययान्त शब्दस्य केवलं णमुल प्रत्ययान्त एकस्य शब्दस्य प्रयोगः न भविष्यति। यदा भविष्यति तदा
द्वित्व विशिष्टस्यैव प्रयोगः भविष्यति। पाठं पाठं, स्मारं स्मारं, वादं वादं, काथं काथं, दृष्टं दृष्टम्, एवं खलु। कार्यं कार्यं, तर्हि तत्र कः प्रत्ययः अवगन्तव्यः? अणमुल प्रत्ययः। द्वितीयः भवति णमुल प्रत्यय। अस्य शब्दस्य अन्ते अक अक अक, तस्य रूपं पाठकः पाठकः, बाधकः, अध्यापकः। तर्हि पाठकः इत्यत्र कः प्रत्ययः? प्रत्ययः। तस्य अणमुल प्रत्ययान्ते किं रूपं भविष्यति? पाठं। बाधकः इत्यत्र कः प्रत्ययः? णमुल। णमुल। वकारस्य दन्तोष्ठम् अणवुल, अणावुल, अणावुल। इसको इससे दांत से दबा, अणावुल, हाँ अणावुल। तर्हि पाठक इत्यत्र कः प्रत्ययः? अणमुल प्रत्ययः। पाठम इत्यत्र कः प्रत्ययः? णमुल। अणमुल प्रत्ययस्य प्रयोगः कथं भवति? यदा क्रियायाः द्वित्वं विवक्षितं स्यात्, जब कोई कर्ता एक ही क्रिया को बार बार कर रहा, वह हंस हंस कर, वह हंस हंस कर, तर्हि हसन क्रिया बारंबारं भवति खलु। अतः तदा हासं हासं, हासम इति प्रथमान्तं पदमस्ति, अव्ययं वर्तते, तस्य रूपं सर्वेषु वचनेषु सर्वासु विभक्तिषु एकमेव भवति, एवं खलु। तर्हि अणमुल प्रत्ययस्य प्रयोगः कुत्र? यदा क्रियायाः पुनः पुनः आवृत्तिर्भवति, तदा कस्य शब्दस्य प्रयोगः? अणमुल प्रत्ययस्य प्रयोगः। अणमुल प्रत्ययस्य प्रयोगः कुत्र? अणमुल प्रत्ययस्य प्रयोगः कुत्र? यत्र कर्ता इत्यस्य प्रयोगः भवति, तस्मिन् अर्थे कारकः इत्यस्य प्रयोगः, एवं खलु। कारकः इत्यस्य प्रयोगः। भाषायां अत्र भाषायां यत्र बाला इति शब्दस्य प्रयोगः भवति खलु, तर्हि बाला शब्दस्य प्रयोग, बाला पढ़ने वाला, जाने वाला, खाने वाला, पीने वाला, बाला शब्दस्य प्रयोगः द्विधा भवति। यदा कस्यचित् हॉबी भवति, हॉबी ज्ञायते न, स्वभावः, अयं कः अस्ति? अयं पाठकः, भविष्यकाले न पठिष्यति, इदानीमपि तस्य स्वभावः वर्तते। तर्हि यत्र बाला शब्दस्य अर्थः स्वभावः, तत्र अणमुल प्रत्ययः। पाठक इत्यस्य न, पाठक इत्यस्य अर्थः पढ़ने वाला, बाधकः इत्यस्य अर्थः बाधकः, बजाने वाला। एवं नास्ति भविष्यकाले स वादनं करिष्यति, तथा नास्ति। तस्य हॉबी अस्ति, गायकः इत्युक्ते गाने वाला। तर्हि अत्र बाला शब्दस्य अर्थः का? हॉबी, स्वभावः, एवं खलु। तर्हि पाठकः इत्यस्यापि अर्थः भवति पठाने वाला, पठिष्यन् इत्यस्यापि अर्थः भवति पढ़ाने वाला। किन्तु पठिष्यन् इत्यस्य कुत्र प्रयोगः? यदा भविष्यकाले स पठनं क्रिया करिष्यति, तदा पठिष्यन् इत्यस्य प्रयोगः, एवं खलु।
न ज्ञातवान्। पाठकः इत्यस्य कः अर्थः? पढ़ने वाला अथवा पढ़ाने वाला। तो पाठक शब्द का जो अर्थ है उसमें वाला है कि नहीं, है ना? और पठिष्यन शब्द का भी क्या अर्थ है? पढ़ने वाला। यहां पर भी वाला है कि नहीं? ये दोनों वाला एक ही है? वाला दोनों एक ही नहीं है ना? क्यों? क्योंकि हॉबी माने स्वभाव। किसी का जो स्वभाव होता है, जैसे अध्यापक का अर्थ होता है अध्यापन करने वाला, ये उसका स्वभाव हो चुका है, पढ़ाना उसका अभाव हो चुका। तो जब स्वभाव अर्थ का बोधक हिंदी भाषा में अथवा बांग्ला भाषा में वाला शब्द हो तो णबुल प्रत्यय का प्रयोग, अध्यापक जैसे बजाने वाला, हाँ, तदा तदा हॉबी न अस्ति तस्य स्वभावः न वर्तते अपितु यदा भविष्यति काले सः तां क्रियां करिष्यति तदा तस्य कृते पठिष्यन्। पठन क्रियां यदि भविष्यति काले करिष्यति तदा देवदत्तः पठिष्यन् वर्तते। करिष्यति स्वभावः नास्ति, इदानीं सः करिष्यति। एवं खलु यदा भवतां स्वभावः वर्तते अध्ययनं तर्हि नाम किमस्ति? आदित्य। आदित्य पढ़ने वाला है, आदित्य पढ़ने वाला है, भवतां स्वभावः अस्ति तर्हि आदित्यः पाठकः वर्तते। अहं गणेश्वरः अध्यापकः वर्तते, मम अध्यापनं स्वभावः अस्ति, किंतु भवताम अध्यापनं स्वभावः नास्ति खलु, तर्हि आप पढ़ाने वाले हैं, तदा भवान पाठकः अस्ति न, भवान पाठयिष्यन् पाठयिष्यन् वर्तते। आप पढ़ाने वाले हैं। भवान कदा पाठयिष्यति? यदा अत्र अधीत्य अध्यापकः भविष्यति तदा भवान पाठयिष्यति। तर्हि अत्र या पाठन क्रिया वर्तते सा क्रिया कदा उत्पत्स्यते? तया क्रियया कदा उत्पत्स्यते? भविष्य काले। तर्हि भविष्य काले यदि क्रिया भविष्यति तदानीं क्षत्रि प्रत्ययस्य प्रयोगः। यदि कस्यचित् स्वभावः वर्तते तदा णबुल प्रत्ययस्य प्रयोगः। गायकः सः कः अस्ति? सिंगर वर्तते। भवति न वा? सः कः अस्ति? वद सः कः अस्ति? गायकः। तर्हि गायनं तस्य स्वभावः अस्ति, अतः तत्र स्यत्रि प्रत्ययस्य गायिष्यन्, सः गायिष्यन् वर्तते इति न प्रयोगः। ज्ञातवान्? किसी गायक को दे करके वह गाने वाला है तर्हि तस्य हिंद्यां संस्कृते अनुवादः कः भविष्यति? गायकः अस्ति, उसका यदि अनुवाद सह गायिष्यन् वर्तते ये करेंगे तो नहीं, तो वो अनुवाद उसका अशुद्ध हो जाएगा, उसका अनुवाद अशुद्ध हो जाएगा। भवान छात्रः वर्तते, अहम अध्यापकः अस्मि, तर्हि मम स्वभावः वर्तते। तत् आंग्ल भाषया किम् उच्यते? हॉबी ठीक है कि पैशन? एवं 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 सम्यक्। पैशन यदा भवति तदा णबुल प्रत्ययस्य प्रयोग। एवं खलु? तर्हि इदानीं कश्चन सिंगर अस्ति, तस्य कृते हिन्द्यां प्रयोगः, वह गाने वाला है, तर्हि अत्र सः गायिष्यन् वर्तते इति अनुवादः न करणीयः, अपितु तस्य अनुवादः कः भविष्यति? गायकः। यतोहि गायनं तस्य पैशन वर्तते, अध्यापनं मम पैशन इत्यस्य स्वभावः। तर्हि स्वभावः वर्तते,
तर्हि तादृश स्थले यदि बाला हिंदिया बांग्ला दिके की होबो वह सिंगर है ना गायक ना हमार अपेक्षा छे आमी बाला वह गाने वाला है গাইবে এইটা তো ভবিষ্যকালে হইব সে গান গায় स्वभाव यदा स्वभावः भविष्यति तदा णवुल् प्रत्ययस्य प्रयोगः मम विषयं भवन्तः अवगतवन्तः न वा दोनों के लिए बाला का प्रयोग होता है लेकिन किस जगह णमुल प्रत्यय का प्रयोग करना है किस जगह स्यत्री का प्रयोग करना है इदम अवगतम खलु इदानीं सन प्रत्यय कदा भवति इच्छायां कर्तुम इच्छति चिकीर्षति कर्तुम इच्छति पठितुम इच्छति गन्तुम इच्छति तर्हि चिकीर्षति इत्यस्य रूपं चिकीर्षति चिकीर्षतः चिकीर्षन्ति चिकीर्षसि पठितुम इच्छति पठिष्यतः गन्तुम इच्छति जिगमिषतः जिगमिषन्ति जिगमिषतः जिगमिषतः जिगमिषामि एवं अवगतवान् इदानीं चिकीर्षति इत्यस्य प्रयोगः कर्तव्यः हिन्द्याम् अर्थः कः भविष्यति वह पाठ करना चाहता है वह पाठ करना चाहता है अस्य द्विधा अनुवादः सः पाठं कर्तुम् इच्छति इति संस्कृते एकः अनुवादः सः पाठं चिकीर्षति इति द्वितीयः अनुवादः वह पाठ करना चाहता है अस्य अनुवादः द्विविधः सः इति एकः अनुवादः इति द्वितीयः अनुवादः तर्हि इदानीं चिकीर्षति इत्यस्य लट् लकारे सर्वेषु वचनेषु प्रयोगः भवद्भिः करणीयः इतः सः तौ ते भवान् भवन्तौ भवन्तः एवं खलु त्वं युवां यूयम् अहम् आवां वयम् एवं खलु किं किं भविष्यति अतो इदानीं तु लट् लकारे प्रयोगः क्रियते तदनन्तरं लट् लकारस्य प्रयोगं कृत्वा क्षत्रि प्रत्यये कथं प्रयोगः भवति सानच प्रत्यये कथं प्रयोगः भवति अक्त प्रत्यये कथं प्रयोगः भवति अक्तवतु प्रत्यये कथं प्रयोगः भवति इति बोधयिष्यामि अतः प्रारम्भतः भवतु सः वह कार्य करना चाहता है ना द्विविधा अनुवादः सः कार्यं कर्तुम् इच्छति सः कार्यं चिकीर्षति ते कार्यं कर्तुम् इच्छन्ति ते कार्यं चिकीर्षन्ति युवा कार्यं कर्तुम् इच्छतः युवा कार्यं चिकीर्षतः अहं कार्यं कर्तुम् इच्छामि अहं कार्यं चिकीर्षामि
वयं कार्यं कर्तुम् इच्छामः वयं कार्यं चिकीर्षामः सः वक्तुम् इच्छति वक्तुम् इच्छति इत्युक्ते विवक्षति सन्नन्ते वक्तुम् इच्छति तर्हि विवक्षति इत्यस्य रूपं विवक्षामः तर्हि सः वक्तुम् इच्छति सः वक्तुम् इच्छति विवक्षति विवक्षति वद विवक्षति हाँ हाँ ते वक्तुम् इच्छन्ति ते संस्कृतं विवक्षन्ति ते संस्कृतं विवक्षति युवां संस्कृतं विवक्षतः अहं संस्कृतं वक्तुम् इच्छामि अहं संस्कृतं विवक्षामि वयं संस्कृतं विवक्षामः सः अनुवादं पठितुम् इच्छति सः अनुवादं पठितुम् इच्छति पठितुम् इच्छति इति हाँ सः अनुवादं सः अनुवादं पठितुम् इच्छति सः अनुवादं पिपठिष्यति ते अनुवादं पठितुम् इच्छन्ति ते अनुवादं पिपठिष्यन्ति युवा अनुवादं पठितुम् इच्छतः युवा अनुवादं पिपठिष्यतः अहम् अनुवादं पठितुम् इच्छामि अहम् अनुवादं पिपठिष्यामि वयम् अनुवादं पठितुम् इच्छामः वयम् अनुवादं पिपठिष्यामः अत्र लट्लकारस्य तिङन्ते प्रयोगं भवन्तः अजानन् खलु अजानन् न वा उच्चैः वक्तव्यम् आम् इदानीं क्षत्रि प्रत्ययेपि प्रयोगः भविष्यति खलु यतोहि सन्नन्तस्यापि धातु संज्ञा भवति क्षत्रि प्रत्ययः कस्मात् भवति धातोः क्षत्रि प्रत्ययः कस्मात् भवति धातोः तर्हि चिकीर्ष इत्यस्य यदि धातु संज्ञा वर्तते तर्हि यथा क्री इत्यस्य धातु संज्ञा भवति तदा क्री इत्यस्मात् धातोः क्षत्रि प्रत्यये किं रूपं भवति कुर्वन् तर्हि चिकीर्ष इत्यस्य धातु संज्ञा भविष्यति तर्हि तस्मात् किं रूपं भविष्यति चिकीर्षन् पुल्लिङ्गे किं रूपं भविष्यति तर्हि तस्य रूपं कथं चलिष्यति भवच्छब्दवत् एकवारं रूपं चालयन्तु हाँ इदानीं चिकीर्षन् इत्यस्य प्रयोगः कथं भविष्यति करना चाहता है
वह कार्य करना चाहता है। तस्य कृते इदानीं त्रिविधः अनुवादः। सः कार्यं कर्तुम् इच्छति इति एकः अनुवादः, सः कार्यं चिकीर्षति इति द्वितीयः अनुवादः, सः कार्यं चिकीर्षन् अस्ति इति त्रिविधः अनुवादः। कथं भविष्यति छात्राः? सः वह कार्य करना चाहता है। अस्य हिंदी वाक्यस्य अनुवादः कतिविधः? त्रिविधः। कः? सः कार्यं कर्तुम् इच्छति, सः कार्यं चिकीर्षति, सः कार्यं चिकीर्षन् अस्ति। वह पाठ पढ़ना चाहता है। अस्य अनुवादः कतिविधः? त्रिविधः। हाँ, सः पाठं पठितुम् इच्छति, सः पाठं पिपठिष्यति, सः पाठं पिपठिष्यन् अस्ति। ज्ञातवान् खलु? तर्हि इदानीं चिकीर्षन् इत्यस्य प्रयोगः कथं भवति? एवञ्च एकस्य वाक्यस्य कतिविधः अनुवादः? काव्य मेघदूते सप्रत्यग्रैः कुटजकुस्मै कल्पितार्घाय तस्मै प्रीतः प्रीति प्रमुख वचनम स्वागतम व्याजहार। सप्रत्यग्रैः कुटजकुसुमै कल्पितार्घाय तस्मै प्रीतः प्रीति प्रमुख वचनम स्वागतम व्याजहार। प्रीतः प्रीति प्रमुख वचनम, वचनम कीदृशं स्यात्? प्रीतः प्रीति प्रमुख वचनम। वचनम कीदृशं भवेत्? अस्माकं वचनम कीदृशं भवेत् इति किरातार्जुनीये अपि निर्दिष्टं वर्तते, एवञ्च मेघदूतेपि निर्दिष्टम्। अस्माकं वचनम, वचनम इत्युक्ते वाक्यं कीदृशं भवेत्? प्रीतः प्रीति प्रमुख वचनम् इदम् एकं। द्वितीयम् इत्युक्ते यथा हिन्द्यां वाक्यप्रयोगः वर्तते तद्वदेव वाक्यप्रयोगः। यदा तादृशानि वाक्यानि कीदृशानि भवन्ति? सन्नन्ते यदि प्रयोगः, प्रथमं वाक्यं सन्नन्ते यदि आरब्धं चेत् अस्माकं यावत् पर्यन्तं भाषणं भवति तावत् पर्यन्तं सन्नन्त रूपाणामेव प्रयोगः। ज्ञातवान् खलु? यदि प्रथमे वाक्ये आत्मनेपद धातोः प्रयोगः तर्हि संपूर्णेऽपि भाषणे व्याख्याने आत्मनेपद धातुरेव प्रयोगः इति वाक्यस्य सौन्दर्यं भवति। पुनः अस्माकं वचनं कीदृशं स्यात्? तर्हि किरातार्जुनीये ससौष्ठवौदार्य विशेषशालिनीं विनिश्चितार्थाम् इति वाचमाददे। सः इत्युक्ते वनेचरः, युधिष्ठिरस्य गुप्तचरः वनेचरः किरातः दुर्योधनस्य वृत्तान्तं ज्ञातुं तस्य राज्यं गतवान् आसीत् वनेचरः। ततः दुर्योधनस्य सर्वं वृत्तान्तम् आगत्य युधिष्ठिरं श्रावयति। तर्हि श्रावयति चेत् वाक्य प्रयोग द्वारा एव तत्रत्यं ज्ञातं वृत्तान्तं सः श्रावयितुं शक्नोति।
वाक्य प्रयोगम अंतरेण कश्चन गुप्तचरः सूचनां दातुम् अर्हति। भवान् न अवगच्छति। कुत्र अस्ति मनः? गृहे? अत्र तु नास्ति। कुत्र आसीत्? वद, सत्यं वद, कुत्र आसीत्? न, अत्र नासीत्, मध्ये क्वचित् मनः गतवत् आसीत्। किरातस्य एवं। तर्हि किरातः युधिष्ठिराय सूचनां ददाति, युधिष्ठिरं सूचयति। कस्य वृत्तान्तं? दुर्योधनस्य। दुर्योधनस्य राज्ये कथं व्यवस्था वर्तते, प्रजाः कथं सन्ति इति सूचयति युधिष्ठिरं किरातः, गुप्तचरः। तदा सः गुप्तचरः कथं सूचयिष्यति? वाक्य प्रयोगं कृत्वैव। वाक्य प्रयोगम् अहम् इतः भवतः प्रेषयामि, गोशालायां गच्छ, तत्र किं किं भवति इति सर्वं मां सूचय। भवान् गच्छति, तत्रत्यं वृत्तान्तं ज्ञात्वा आगच्छति, तर्हि मां कथं सूचयिष्यति भवान्? वाक्य प्रयोगं कृत्वा, एवं खलु? तर्हि वाक्य प्रयोगं कृत्वा मां सूचयति चेत् भवतां वाक्यं कीदृशं स्यात्? तर्हि सः वदति, भारविः वदति, सौष्ठवौदार्य विशेषशालिनीं विनिश्चितार्थां वाचम् आददे। वाचम् इत्युक्ते वाणी। वाणी कीदृशी वर्तते? विनिश्चितार्था वाणी वर्तते। विनिश्चितः अर्थः यस्याः वाण्याः सा वाणी विनिश्चितार्था इत्युक्ते यस्य शब्दस्य अर्थः निश्चितः वर्तते, तस्य शब्दस्य श्रवणेन डाउट न भवति, संदेहः न भवति। तादृशः शब्दः कीदृशः भवति? विनिश्चितार्थः। एवं खलु? सौष्ठवौदार्य विशेषशालिनी वाणी कीदृशी वर्तते? सौष्ठवौदार्य विशेषशालिनी वाणी वर्तते। विनिश्चितार्थापि वाणी अस्ति। तर्हि वाण्याः सौष्ठवं किं वर्तते? यस्य अर्थस्य कृते यस्य शब्दस्य प्रयोगः करणीयः स एव शब्दः प्रयुज्यते, तदा वाण्याः सौष्ठवं भवति। ज्ञातवान् खलु? यस्य अर्थस्य कृते यस्य शब्दस्य प्रयोगः निश्चितः, तस्यैव यदि प्रयोगः क्रियते, तदा वाण्याः सौष्ठवं भवति। यदि यथा वृत्तान्ते इदं वक्तव्यमस्ति, कश्चन श्वा कुक्कुरः आसीत् खलु, स भाव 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 करोति स्म, तदा आगत्य वक्तव्यमस्ति, तत् वृत्तान्तम् आगत्य अत्र वक्तव्यं वर्तते, तर्हि कथं वदिष्यन्ति? बोलना है कि कुत्ता वहां बोल रहा था, तर्हि किं वदिष्यति? हाँ, वद वद। कुक्कुरः, बोलो। हाँ, भवान् वदतु। कुक्कुर ज्ञातवान्? कुक्कुर इत्युक्ते शुनकः। हाँ, डॉग। तर्हि सः वह माने कुत्ता बोल रहा था, तर्हि किं वक्तव्य? अस्य अनुवादः कः भविष्यति? सः कुक्कुरः
भाषमान ये सब का सब अनुवाद जो है न तो विनिश्चितार्थक है और न तो ये ऐसा वाक्य बोलेंगे कुक्कुरः भासते स्म, भासमानः आसीत, वदन आसीत, वदति स्म, ये सब ये ऐसा अगर वाक्य प्रयोग किए तो वाणी जो है नहीं, वाणी जो है, वाणी का सौष्ठव जो है, सौंदर्य वो नष्ट हो जाता है। क्या होना चाहिए? कुक्कुरः बुक्कति स्म, बुक्कति, कुक्कुरः बुक्कति, भासते न खलु, भाषणं न करोति खलु, बुक्कति, बुक्कति, भाव भाव, बुक्कति इत्यस्य अर्थः भाव भाव एवं भवति खलु। तर्हि स कुक्कुरः भासते, वदति, वदति भक्ति न अपितु बुक्कति। यदि बुक्कति, कुक्कुरः बुक्कति, बुक्कति अयम अनुवादः भवति तदा कुक्कुरः बुक्कति इति वाचः सौष्ठवं भवति। एवं खलु? यतोहि यस्य अर्थस्य कृते यस्य शब्दस्य प्रयोगः भाव भाव इत्यस्य कृते कस्य प्रयोगः? बुक्कति इत्यस्यैव प्रयोगः दर्शितः वर्तते धातुपाठे। यदि तस्य धातोः प्रयोगः एतदर्थबोधनाय भवद्भिः क्रियमाणः वर्तते तदा एव वाण्याः सौष्ठवं भवति, अन्यथा वाण्याः सौष्ठवं न भवति। एवं खलु? तर्हि सः किरातः एवं विधं शब्दं वदति स्म, यस्य अर्थस्य कृते यः शब्दः निर्धारितः स एव। इदानीम् आङ्ग्लभाषायामपि भवति खलु, यदा अश्वः हिनहिनायते, अश्वस्य ध्वनिः कथं भवति? तस्य कृते पर्टिकुलर एकः शब्दः अस्ति न वा? गजस्य यः ध्वनिः वर्तते तस्य कृते एकः शब्दः अस्ति न वा? अस्ति खलु? तत् आङ्ग्लभाषायां वर्तते खलु? तद्वत् अस्माकं संस्कृतभाषां दृष्ट्वा एव आङ्ग्लभाषायां तादृशाः शब्दाः निर्मिताः। तर्हि अस्माकं संस्कृतभाषायां तु पूर्वतः एव तादृशाः शब्दाः सन्ति खलु? अतः यस्य अर्थस्य कृते यः शब्दः प्रयोक्तव्यः स एव शब्दः यदा प्रयुज्यते तदा पाण्याः सौष्ठवं भवति। एवं खलु? संस्कृत भाषायां कुत्र समासः अस्ति खलु? तर्हि कुत्र समासः प्रयोक्तव्यः, कुत्र समासः न प्रयोक्तव्यः, इयमपि व्यवस्था अर्थानुरोधेन भवति। बहुत्र यदि समासः न क्रियते तदा भिन्नस्य अर्थस्य बोधः भवति। समासः यदि क्रियते तदा विपरीत अर्थस्य बोधः भवति। अत्र पश्यतु, अत्र यथा देवप्रियः शब्दः वर्तते, देवप्रियः अस्ति खलु? यथा राजपुरुषः इत्यस्य विग्रहवाक्यं किं भवति? राज्ञः पुरुषः। तद्वत् देवप्रियः इत्यस्य अथवा देवानां प्रियः। तर्हि देवानां प्रियः इति शब्दः उच्यते, समासः न क्रियते, तर्हि अस्य शब्दस्य अर्थः भवति मूर्खः। देवानां प्रियः सः चैत्रः देवानां प्रियः वर्तते इत्युक्ते मूर्खः वर्तते। चैत्रः देवप्रियः अस्ति इत्युक्ते भक्तः वर्तते। देवप्रियः समासः कृतः खलु? तर्हि समासे कृते देवप्रिय शब्दस्य अर्थः भवति भक्तः। यदि समासः न क्रियते चेत् देवप्रियः इत्यस्य अर्थः भवति, समासः न क्रियते तदा मूर्खः। तर्हि इदानीं मूर्खस्य अर्थस्य बोधनाय
देवानां प्रियः इति असमस्त शब्द प्रयोग एव करणीयः एवं खलु। तस्य स्थाने यदि समस्त शब्दस्य प्रयोगः क्रियते चेत् किं किं भक्तार्थ मूर्खार्थ न भविष्यति खलु। तर्हि वाण्याः सौष्ठवं नङ्क्ष्यति, वाणी का जो सौंदर्य है वो नष्ट हो जाएगा। अर्थ करना है मूर्ख और कर दिए भक्त एवं खलु। सौंदर्यम अपि कदा वर्धते, सौंदर्यम कदा वर्धते। इदानीमस्ति इतः गत्वा स्नानादिकं करिष्यति खलु, तैलादिकं शिरसि लेपयिष्यन्ति खलु। तर्हि इदानीं सौंदर्य साधनानि बहूनि भवन्ति खलु, न भवन्ति। यत् सौंदर्य साधनं यत्र उपयोक्तव्यं वर्तते तत्र तस्य साधनस्य उपयोगः न क्रियते, अन्यत्र क्रियते, तदा सौंदर्यं शरीरे वर्धितं भवति भवति न भवति। इदानीं नेल पालिश अस्ति खलु, कज्जलं भवति खलु, कज्जलेन सौंदर्यं वर्धते न वा। तर्हि कज्जलं कुत्र लेपनीयं? चक्षुषोः क्या क्या पक्ष्मणि नेत्रयोः एवं चक्षुषोः नेत्रयोः कज्जलं लेपनीयं खलु, तदा सौंदर्यं वर्धते। तर्हि सौंदर्य साधनं यत् कज्जलं वर्तते तद् यदि नेत्रयोः उपयुज्यते तदा सौंदर्यं वर्धते। कज्जलं यदि मुखे उपयुज्यते तदा सौंदर्यं वर्धते। एवमेव नेल पालिश भवति खलु, तद् यदि नखेषु उपयुज्यते तदा सौंदर्यं वर्धते, यदि शिरसि उपयुज्यते तदा रेतवत् भविष्यति न। अतः यस्य उपयोगः यत्र निश्चितः वर्तते तत्रैव उपयोगः यदि क्रियते चेत् सौंदर्यं वर्धते। स्थान भ्रष्टाः न शोभन्ते। स्थान भ्रष्टाः न शोभन्ते नखा दंताः केशा नखा नगा। स्थान भ्रष्टाः न शोभन्ते दंताः केशा नखा नगा। इदानीं वाक्ये पदप्रयोगः अपि करणीयः भवति खलु। तर्हि कस्य पदस्य कुत्र प्रयोगः करणीयः अयमपि नियमः वर्तते। विशेषणवाचकं यदि पदं पूर्वं वाक्ये प्रयोक्तव्यं चेत् विशेष्यवाचकात् पदात् पूर्वमेव विशेषणवाचक पदस्य प्रयोगः करणीयः एवं खलु। जैसे गाय काली है, कृष्णा गौः वर्तते, ऐसा न करके गौः वर्तते कृष्णा ऐसा प्रयोग कर दीजिए। इदम वो अपि वाक्यम साधु वर्तते, वाक्यस्य असाधुत्वं न भवति, किंतु शुक्ल विशेषणवाचक शुक्ल शब्दस्य यत्र स्थानमासीत् तस्य स्थानस्य भवद्भिः किं कृतं? परिवर्तनं कृतं। किं कृतं? तर्हि इदानीं शुक्ल शब्द स्थान भ्रष्टः जातः। तर्हि स्थान भ्रष्टाः न शोभन्ते। यदा स्थान
स्थानस्य परिवर्तनं भवति तदा शोभा न भवति। कुतः? तदा दृष्टान्तः वर्तते, स्थानभ्रष्टाः न शोभन्ते दन्ताः केशाः नखा नगा। दन्ताः यदि मुखे सन्ति तदा मुखस्य शोभां वर्धयन्ति न वा? किन्तु इमे दन्ताः कुत्र सन्ति? अत्र सन्ति। ते दन्ताः यदि अत्र भवेयुः, 32 संख्याकाः दन्ताः अत्र भवेयुः, तथा दन्ताः मुखे शोभिष्यन्ते। तर्हि यदि दन्तानां स्थान परिवर्तनं भवति चेत् दन्ताः शोभिष्यन्ते न। एवमेव अत्र नखाः वर्तन्ते, हस्तयोः उभयोः हस्तयोः 10 नखाः सन्ति। यदि हस्तयोः नखाः सन्ति चेत् नखाः शोभन्ते। यदि लम्बायमानाः नखाः शिरसि एवं स्युः 10 नखाः, तदा नखाः शिरसि स्थिताः नखाः शोभिष्यन्ते। केशाः शिरसि सन्ति चेत् शोभन्ते। यदि इमे केशाः अत्र न भवेत्, अत्र मुखे भवेत्, इमे केशाः यदि शिरसि न भवेयुः, केशाः मुखे भवेयुः, नेत्रयोः भवेयुः, हस्तयोः भवेयुः, आशरीरं केशाः भवेयुः, तदा केशाः शोभन्ते। तर्हि के स्थानभ्रष्टाः न शोभन्ते? दन्ताः केशाः नखा नगाः। नगाः इत्युक्ते नगः अंगूठी। अत्र नगाः कुत्र शोभन्ते? अंगुलिषु एव नगाः शोभन्ते। यदि अत्र स्वर्णांगुलीयकं धारयन्ति भवन्तः चेत् शोभा भवति न वा? यदि इतः स्वर्णांगुलीयकं निस्सार्य नासिकायां धारयन्ति चेत् न वर्धते, नङ्क्ष्यति वा? यत् अस्ति तदपि नङ्क्ष्यति, नश्यति। तरी शोभा तो बढ़ेगा नहीं, जो है वो भी नष्ट हो जाएगा। अतः स्थान भ्रष्टाः न शोभन्ते दन्ताः केशाः नखा नगा। अतः वाक्य प्रयोग काले कस्य शब्दस्य कुत्र स्थानम् अस्ति तस्मिन्नेव स्थाने सः शब्दः प्रयोक्तव्यः, अन्यथा वाक्यस्य शोभा नङ्क्ष्यति। यदि वैसा नहीं करते हैं तो वाक्य की शोभा नष्ट हो जाती। यथा स्थान भ्रष्टाः दन्ताः न शोभन्ते तद्वत् स्थान भ्रष्टाः शब्दाः अपि वाक्ये न शोभन्ते। ज्ञातवान् खलु? तर्हि इदानीं सः कार्यं चिकीर्षन् वर्तते। तौ न वाक्यत्रयं प्रयोक्तव्यम्। शीघ्रं कुर्वन्तु, कालः गच्छति खलु। सः कार्यं कर्तुम् इच्छति, सः कार्यं चिकीर्षति, सः कार्यं चिकीर्षन् अस्ति। ते कार्यं चिकीर्षन्ति, ते कार्यं चिकीर्षन्ति, ते कार्यं चिकीर्षन्तः।
युवां कार्यं कर्तुम् इच्छतः युवां कार्यं चिकीर्षतः युवां कार्यं चिकीर्षतो हाँ चिकीर्षन्तो अस्तः स्तः स्थाः स्था जिह्वां दन्तयो नियोजय स्थाः हाँ सन यूयम् अस्ति खलु यूयमस्ति स्तः किं किम् हाँ अहं कार्यं कर्तुम् इच्छामि अहं कार्यं चिकीर्षामि अहं कार्यं चिकीर्षन्नस्मि वयं कार्यं कर्तुम् इच्छामः वयं कार्यं चिकीर्षामः वयं कार्यं चिकीर्षन्तः चिकीर्षन्तः स्मः चिकीर्षन् कः उक्तवान् कोऽपि चिकीर्षन् इति उक्तवान् अस्तु अस्तु द्वितीयायां कार्यं चिकीर्षन्तं छात्रं सः पश्यति छात्रं सः पश्यति इदानीं द्विवचने प्रयोगः कालः न्यूनः वर्तते खलु इदानीं चिकीर्षन्तम् इति एकवचनस्य प्रयोगः तैः कृतः तदनन्तरं चिकीर्षन्तौ इति द्विवचनस्य ते चिकीर्षतः इति बहुवचनस्य तदनन्तरं पुनः तृतीयायां विभक्तौ एवं खलु कार्यं चिकीर्षतः छात्रे पश्यन्ति कार्यं इदानीं वाक्य शोभा कथम अभी सिखाए ना अरे शोभा बढ़ाओ कार्यं चिकीर्षता छात्रेण सह मम मित्रं जिगमिषति कार्यं चिकीर्षिता इत्यतः अत्र सन्नन्त वाक्यात् आरम्भः जिगमिषति सन्नन्ते तस्य अन्तः कार्यं चिकीर्षता छात्रेण संस्कृतं चिकीर्षता अनुवादं चिकीर्षता छात्रेण सह अहं विवक्ष्यामि जिगमिषामि पिपठिष्यामि एवं खलु वद संस्कृत द्विवचने इदानीं संस्कृत कार्यं चिकीर्षता इत्यस्य द्विवचने किं भवति किं चिकीर्षद्भ्यां संस्कृतं चिकीर्षता उद्योगं चिकीर्षते छात्राय सर्वकारः सर्वकारः उद्योगं चिकीर्षते छात्राय सर्वकारः अत्र सन्नन्त क्रियापदस्य प्रयोगः करणीयः तर्हि चिन्त्यतां कस्य किं किं दातुमिच्छति दित्सति दातुमिच्छति दित्सति तर्हि वद
सर्वकारः थोड़ा यत्न और उत्साह से बोलो। उद्योगे हाँ, वद। हाँ, उद्योगम उद्योगम चिकीर्षद्भ्याम छात्राभ्याम मोदकम न रोरोच्यते। रोरोच्यते रोरोच्यते वद। छात्राभ्यां विलंब न रोरोच्यते। विलंब अच्छा नहीं लगता, बार बार विलंब अच्छा नहीं लगता। जिसको उद्योग चाहिए विलंब अच्छा लगता। भोजनम चिकीर्षद्भ्याम छात्राभ्याम विलंब न रोरोच्यते। छात्राभ्यां विलम्बः न रोरोच्यते। बहुवचने। भवान् त्रुटिं करोति अद्य। वद। हाँ। विलम्बः। हाँ, पंचमी। पंचम्यम् किं किं निधातोः सनि न न इदानीं तु वाक्यप्रयोगः कीदृशः अस्ति? पंचम्याम् एकवचनं। तर्हि श्रोतुमिच्छति इति श्रोतुमिच्छति इति शुश्रूषति। श्रूषति श्रोतुमिच्छति इति एवं खलु। तर्हि यस्मात् श्रूयते ततः तर्हि पंचमी क्रियता। पठितुमिच्छति इति विपठिष्यति तर्हि यस्मात् पठ्यते तस्मात् तर्हि पंचम्याः प्रयोगः कर्तव्यः अस्ति खलु। तो पिपठिष्यति। तर्हि ज्ञानं चिकीर्षतः प्रात् सः विपठिष्यति। पिपठिष तौ पिपठिषतः। अस्तु। हाँ, किम्? हाँ भवति वा। अस्तु। जिगम पिपठिषति कार्यं करि। हाँ, चिकीर्षितः छात्रस्य पुस्तकं सः पिपठिषति दित्सति ईप्सति। आप्तुम इच्छति इति ईप्सति, प्राप्त करना चाहता। ईप्सति आप्तुम इच्छति इति ईप्सति। कार्यं चिकीर्षतु ज्ञातुम इच्छति इति गीप्सति। ज्ञातुम इच्छति इति धातु आप्तुम इच्छति इति ईप्सति। प्राप्तुम इच्छति इति प्रेप्सति। प्रईप्सति प्रेप्सति। प्राप्तुम इच्छति इति हाँ तर्हि हाँ प्रईप्सति प्रेप्सति। हाँ
अस्तु अस्तु सम्यक्। हाँ कार्यं चिकीर्षति छात्रे गुणान् पश्यति। चिकीर्षते, हाँ तर्हि कार्यं चिकीर्षति छात्रे सह गुणान् पश्यति। हाँ? पश्यति द्रष्टुम दिदृक्षति, दिदृक्षति। हाँ कार्यं हाँ चिकीर्षति छात्रे सह गुणान् निरीक्षति। हाँ कार्यं चिकीर्षत्सु छात्रेषु के गुणान् निरीक्षन्ति। एवं खलु। तर्हि क्षत्रि प्रत्यये चिकीर्षन् एवं खलु। आम्। अक्त प्रत्यय चिकीर्षितः, चिकीर्षितः अक्त प्रत्यय चिकीर्षितः अक्तवतु प्रत्यय चिकीर्षितवान्। चिकीर्षितवान्। तर्हि एतेषां सर्वेषां रूपाणां भवद्भिः प्रयोगः करणीयः। ज्ञातवान् न वा? न ज्ञातवान्? आम्। तर्हि इदानीं भवतां जलपानस्य कालः जातः वर्तते। किं किं किं? हाँ पृच्छन्तु। सः विद्यालयं गच्छति, सः विद्यालये गच्छति, द्वयोः वाक्ययोः कः भेदः? यदा अधिकरण विवक्षा भवति, न केवलं द्वयो, अत्र वाक्यद्वयमेव भविष्यति। सः विद्यालयं गच्छति, सः विद्यालये गच्छति, सः विद्यालयाय गच्छति इति वाक्यत्रयं भविष्यति। तर्हि विद्यालयस्य यदा कर्मत्वेन विवक्षा भवति तदा सः विद्यालयं गच्छति इति वाक्यम्। विद्यालयस्य यदा अधिकरणत्वेन विवक्षा भवति तदा सः विद्यालये गच्छति। यदा विद्यालयस्य संप्रदानत्वेन विवक्षा भवति तदा सः विद्यालयाय गच्छति। अत्र द्वितीया भवति कर्मणि द्वितीया इति सूत्रेण, सप्तमी भवति सप्तम्यधिकरणे इति सूत्रेण, चतुर्थी भवति द्वितीया चतुर्थौ चेष्टायाम् अनध्वनौ। तर्हि अत्र द्वितीयापि भवति विकल्पेन चतुर्थी अपि भवति। तर्हि द्वितीया चतुर्थौ चेष्टायाम् इति सूत्रेण चतुर्थी, कर्मणि द्वितीया इति सूत्रेण द्वितीया, एवञ्च सप्तम्यधिकरणे इति सूत्रेण सप्तमी। तिसृणां विभक्तीनाम् अपि साधुत्वं वर्तते। अवगतवान्? एकः प्रश्नः। हाँ वदतु। हे रामः त्वं गृहं गच्छ। हे राम त्वं गृहं गच्छ। अस्मिन् स्थले केवलं त्वम् इति शब्दस्य प्रयोगः किमर्थं क्रियते? भवान् गृहं गच्छ इति प्रयुक्तुं शक्यते वा? न, इदानीं संबोधन विभक्तेः यत्र प्रयोगः भवति खलु तत्र संबोध्यतावच्छेदकं भवति युष्मत् शब्दत्वमेव। जब किसी को संबोधन संस्कृत में करते हैं तो उसको, जिसको संबोधन करते हैं वो हुआ संबोध्य। संबोध्यतावच्छेदक हमेशा युष्मत् शब्दत्व ही होता है, भवत् शब्दत्व अथवा अस्मत् शब्दत्व नहीं होता है। भो अहम गच्छामि, अत्र अहम आत्मानं संबोधयितुं सः न शक्नोति। अतः संबोध्यतावच्छेदकं किं भवति? युष्मत् शब्दत्वम्। संबोधन विभक्ति स्थले संबोध्यतावच्छेदकं किं भवति? तदा अतएव राम, मोहन, श्याम, कृष्ण इत्यादीनां प्रयोगानन्तरं युष्मत् शब्दस्य प्रयोगः क्रियते।
एवंच संबोधन विभक्तौ सर्वदा मध्यम पुरुष एक वचन द्विवचन बहुवचनानाम् एव प्रयोगः भवति, अन्येषां प्रयोगः न भवति। तर्हि कश्चन आचार्यः अस्ति, हाँ हे आचार्याः इति, हाँ तत्र त्वं युष्मत् शब्दस्य प्रयोगः कर्तुं शक्यते। एवं लोके अवधारणा अस्ति यत् युष्मत् शब्दस्य प्रयोगः कनिष्ठस्य कृते भवति, किन्तु संस्कृते पुरा काले तथा न आसीत् खलु। त्वमेव माता च पिता त्वमेव अस्ति खलु। तर्हि इदानीं मातुः स्थानम् अस्माकं जीवने सर्वोत्कृष्टं वर्तते। मातरम् उद्दिश्य त्वं शब्दस्य प्रयोगः अस्ति न वा? पितरम् उद्दिश्य ईश्वरम् उद्दिश्य अस्ति न वा? अस्ति। तर्हि लोके एवं भाषां दृष्ट्वा भाषायां किं भवति? तुम शब्दस्य प्रयोगः कनिष्ठस्य कृते भवति, एवं खलु। तद्दृष्ट्या युष्मत् शब्दस्यापि प्रयोगः कनिष्ठस्य कृते, किन्तु तथा नास्ति, तथा न वर्तते, एवं भवति स्म पुरा। अतः बहुत्र देवानां कृते अस्माकं ज्येष्ठानां कृते युष्मत् शब्दस्य प्रयोगः कृतः वर्तते। इदानीन्तने तु भो आचार्य त्वम् इति वाक्य प्रयोगः न करणीयः, यतोहि यदपि शुद्धं लोक विरुद्धं नाचरणीयं नाचरणीयं। यद्यपि शुद्धं भवति, भो गुरो त्वं कुत्र गच्छसि इति वाक्यं शुद्धमस्ति, तथापि इदानीं लोके तादृशं वाक्यं न प्रयुज्यते। अतः इदानीं लोकः इत्युक्ते वयं यस्मिन् काले भवामः स काल एव लोकः। तर्हि एकविंशतिशताब्द्यां वयं भवामः, अतः ये 21वीं शताब्दी, एकविंशतिशताब्दी एव अस्माकं लोकः वर्तते। अस्यां शताब्द्यां तु तथा प्रयोगः न भवति, अतः प्रयोगः तथा न करणीयः। ज्ञातवान् खलु? क्रियते चेत् तस्य प्रयोगस्य असाधुत्वं न भवति, प्रयोगस्तु साधुरेव वर्तते। अवगतवान्? अस्तु, अन्तिमः प्रश्नः। हाँ, त्वप्रत्यय इति प्रत्ययस्य केवलं कर्मणि वाच्ये प्रयोगः भवति, किन्तु सः विद्यालयं गतः। हाँ, अत्र तदर्थं विशेष सूत्रं वर्तते, गत्यर्थाकर्मक इति सूत्रमस्ति। गत्यर्थक धातोः अकर्मक धातोः कर्तरि अपि अक्त प्रत्ययः भवति। गत्यर्थाकर्मक इति सूत्रेण गत्यर्थक धातोः अकर्मक धातोः कर्तरि अपि प्रयोगः भवति। सः हसितः, सः शयितः अस्ति खलु। यदा अकर्मक धातोः भावे एव अक्त प्रत्ययः स्यात् तर्हि तेन शयितम् इदमेव रूपं स्यात् खलु। सः हसितः इति घटः नष्टः इति प्रयोगः भवति न वा? नश धातु अकर्मकः वर्तते खलु। तर्हि घटेन नष्टम् अयम एव प्रयोगः स्यात्, किन्तु घटः नष्टः, भोजनं नष्टम् इति प्रयोगः भवति न वा? अतः तदर्थं विशेष सूत्रं वर्तते। गत्यर्थक धातोः अकर्मक धातोः कर्तरि अर्थे अक्त प्रत्ययः भवति। ज्ञातवान् खलु? संबोधनस्य विभक्ति इति नाम भवितुं शक्यते। संबोधने प्रथमा विभक्तिः भवति। यथा प्रातिपदिकार्थे प्रथमा विभक्तिः, तद्वत् संबोधने प्रथमा विभक्तिः। संबोधन विभक्ति इत्यस्य अर्थः भवति संबोधने अर्थे विहिता विभक्तिः, संबोधन विभक्तिः। मध्यमपदे लोपी समासः। कदाचित् प्रश्नाः आगच्छन्ति एवं, नाम अत्र संबोधन प्रथमा इति ऑप्शन्स मध्ये भवति, विकल्पेषु संबोधन प्रथमा इति अपि च अन्याः विभक्तयः अपि तत्र भवन्ति। तत्र कथं भवतां प्रश्नम् अहं न अवगतवान्, किं भवान् वक्तुम् इच्छति? फिल इन द ब्लैंक्स वत् भवति, फिल इन द ब्लैंक्स वत् भवति। अत्र तत्र संबोधनस्य कोऽपि रूपं, किमपि रूपं तत्र स्थापनीयं भवति।
हाँ आम् तत्र सम्बोधनम् ऑप्शन्स् मध्ये विकल्पेषु तत्र सम्बोधन प्रथमा एवम् एवं दत्तं भवन्ति तत्र किं चूस् कर्तव्यम् इत्युक्ते सम्बोधन रूपं भवति खलु यथा हे रमे इति रूपं राम वर्तते राम इति कस्यां विभक्तौ अस्ति इति प्रश्नः। सम्बोधनम् इति चूज कर्तव्यम् तदेव सम्बोधनस्य किं विभक्तित्वम् अस्ति वा संबोधन विभक्ति इत्युक्ते संबोधने अर्थे विहिता विभक्ति संबोधन विभक्ति संबोधन प्रथमा भवति खलु तर्हि संबोधने अर्थे विहिता प्रथमा संबोधने विहिता संबोधन विहिता संबोधन विहिता चासौ प्रथमा च इति संबोधन प्रथमा मध्यम पद लोपी समासः प्रथमा न न न न न प्रथमा इत्युक्ते यदि हे राम इत्यत्र का विभक्तिः तर्हि यदि विकल्पेषु मध्ये संबोधनम् अस्ति प्रथमा अस्ति चेत् संबोधनम् एव अत्र चूज कर्तव्यम् ज्ञातवान् तस्य अभिप्रायः कः भवति संबोधन प्रथमा वर्तते अर्थात संबोधन विहित प्रथमा अस्ति हे राम इत्यत्र ज्ञातवान् प्रातिपदिकार्थ प्रथमा इत्युक्ते प्रातिपदिकार्थे विहिता प्रथमा प्रातिपदिकार्थ प्रथमा अत्र सर्वत्रापि मध्यम पद लोपी समासः अवगन्तव्यः ज्ञातवान् खलु सानच प्रत्यये कुत्र आनः कुत्र मानः भवति यदा सानच प्रत्यये शप विकरणं भवति शप शप एवं खलु तर्हि यत्र शप विकरणं भवति तत्र मान भवति आने मुक् इति सूत्रं वर्तते आने परतः यदि ह्रस्वः अकारः भवति तर्हि तस्य मुक् आगमो भवति यथा पच आन इति स्थिते पच इत्यत्र चकारोत्तरवर्ती अकारः अस्ति न वा तर्हि आन अग्रे भवति ततः पूर्वं यदि अकारः भवति तदा मुगागमः भवति एवं ज्ञातवान् न वा अर्थात भ्वादिगणीया ये धातवः वर्तन्ते तुदादिगणीयाः ये धातवः वर्तन्ते तेभ्यः सर्वेभ्यः धातुभ्यः शानच प्रत्यय कृते मान भवति किन्तु यत्र आन इत्यतः पूर्वम् अकारः न भवति तत्र मुगागमः न भवति ज्ञातवान् तर्हि कुत्र मान भविष्यति यदा शप् प्रत्ययः वर्तते तत्र मान यत्र शप् प्रत्ययः न वर्तते तत्र आन एवं खलु अस्तु ओम शांति शांति हरि ओम श्री राम कृष्णार्पणमस्तु।
यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्।